शुभं भवतु काश्यपावत्तारणे कृपत्रयाविषये
श्रीवल्ली नायिकानां कन्या चतुस्तारपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु निर्गुण निरञ्जन निर्विकल्प निरामय निराख्यात पंचाविषय प्रवरामिद परमशमद गोत्रोद्भवस्य श्री सदाशिव शर्मणो नप्त्रे महादेश्वर शर्मणः पौत्राय पार्वती समेत श्री काशी विश्वेश्वर शर्मणः पुत्राय परमशमद गोत्रोद्भवाय श्री सुब्रह्मण्येश्वर शर्मणे वराय ऋणीमहे ऋणीभ्यो देवस्य तादृशप्रदमे अश्विनो राहुभ्याः पूष्णोहस्ताभ्यां प्रतिगृह्णामि ॐ इमां कन्यां तुभ्यमहं लीलाविलोन्महोत्सवकर्मभ्यः प्रतिपादयामि ॐ राजात्मा वर्णो देवि दक्षिणे पशुपतये कन्या ॐ तेनामृतमस्य वयोधात्रे वयोमध्यमसप्रतिगृहीत्रे कैलं कस्मादान कामः कामाय कामो दाता कामप्रतिगृहीता कामगुं समुद्रमाविशा कामेन स्वा प्रतिगृह्णामि कामेन ते एषा ते कामदक्षिणा ताणस्तां गिरतः प्रतिगृह्णातु श्री सुब्रह्मण्येश्वर स्वामिनः वरद सुप्रीता सुप्रसन्ना वरदो भवतु लक्ष्मी संयुज विग्रहो विदहरि ब्रह्मा जगत्कारणो देवेशो हुतः देवेश्वरः को नमः आदेशः पवनश्च किन्नरपतिरुद्रो विदिक्पालकाः कल्याणो कृतस्परस्य भवतां कुर्यात् सदा मङ्गलम् सावधाना सुमुहूर्ते सावधाना सुलग्ने श्री सुब्रह्मण्येश्वर प्रीतये सावधाना लक्ष्मी सर्वजगत्प्रिये शुभदा भूमिश्री भारती छाया सूर्यमधो पुरोगमनया स्वाहा सुधारुन्दरी देवी वारुणकन्यका वनसुधा हरियाण सूर्यावती तत्परस्य भवतां कुर्यात् सदा मङ्गलम् सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना श्री सुब्रह्मण्येश्वर चिन्तन सावधाना तदेव लग्नं युजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव गौरीबलेते प्रियं स्मरामि सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना श्री सुब्रह्मण्येश्वर चिन्तन सावधाना सुमुहूर्त వాసనమైంది అందరికీ కూడా దీర్ఘకాల పిల్లలు చూపిస్తున్నారు दुर्गा
भुवेम परमात्मदत्तातु सनः पर्जदति दुर्गाणि विश्वाक्षामद्देवो अधिदुरिताग्निः प्रत्नोषि कमेभ्यो अध्वरेषु धनाक्षभो दानव्यत्तदर्शि स्वाञ्चाग्ने तनवं विप्रयस्वास्मभ्यञ्जसौ भगमायुजस्वा गोभिर्विष्टमयिरो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीन् लोकयमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् माङ्गल्यगौरीदेव्यै नमः वस्त्रं शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रयज्ञोपवीतार्थे अक्षरां समर्पयामि दिव्यश्री परिमलचन्दनं समर्पयामि ॐ ऐं ह्रीं श्रीं चञ्चलायै नमः पादौ पूजयामि ॐ ऐं ह्रीं श्रीं चपलायै नमः जिह्वे पूजयामि ॐ ऐं ह्रीं श्रीं सर्वमङ्गलायै नमः जाते पूजयामि ॐ ऐं ह्रीं श्रीं भद्रकायै नमः गुरु पूजयामि ॐ ऐं ह्रीं श्रीं कमलिन्यै नमः कटिं पूजयामि ॐ ऐं ह्रीं श्रीं शिवायै नमः नाभिं पूजयामि ॐ ऐं ह्रीं श्रीं क्षमायै नमः उदरं पूजयामि ॐ ऐं ह्रीं श्रीं गौर्यै नमः हृदयं पूजयामि ॐ ऐं ह्रीं श्रीं कम्बुकण्ठे नमः कण्ठं पूजयामि ॐ ऐं ह्रीं श्रीं सुवासिन्यै नमः मुखं पूजयामि ॐ ऐं ह्रीं श्रीं दुष्स्वरूपायै नमः नासिकां पूजयामि ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै नमः ललाटं पूजयामि ॐ ऐं ह्रीं श्रीं स्वर्णकुण्डलायै नमः कर्णद्वयं पूजयामि ॐ ऐं ह्रीं श्रीं शान्त्यै नमः सर्वाणि इष्टानि पूजयामि जय
చొక్కాలు తీసిరావాలి మగవాళ్ళు. చొక్కాలు ఇక్కడ వచ్చిన వాళ్ళే పోయింది అమ్మవారికి.
देवदेनाथवेदा श्री सुब्रह्मण्येश्वर स्वामी नमः मंगलनीराजनंदर्शयामि मंत्रपुष्पं समर्पयामि अंदर प्रदक्षिण చేసుకోండి ओम ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्मा शिवो मे अस्मृता शिवो आत्मा प्रार्थना प्रदक्षिण नमस्काराय ఈనాటి శ్రీ వల్లి దేవసేనాథ మీద శ్రీ సుబ్రహ్మణ్యేశ్వర స్వామి వారి కళ్యాణ మహోత్సవములు Siri